ॐ जपाकुसुम सङ्काशं काश्यपेयं महाकृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ दधीशं तुषारामं चिरोदारणवसम्भवं नमामि शशीनं सोमं सम्भोरुकुटभूषणम् ॐ धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुरुपेतं तं बुधं प्रणमाम्यहम् ॐ देवानां च ऋषीणां च गुरुचाञ्चलसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् ॐ ह्रीं कुन्दं मृडालाभं दैत्यानां परं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्कण्डसम्भुतं तं नमामि शनैश्चरं तं नमामि शनैश्चरं तं नमामि शनैश्चरम्